तृतीयं शतकं नवमस्तबकः मन्दहासः आर्यावृत्तम्। शारदवलक्षपक्षक्षणदा वैमल्यशिक्षकोऽस्माकं जागर्तुरक्षणाय स्थानु पुरन्द्रीमुखविकासः। व्याख्यानं हर्षस्य प्रत्याख्यानं शरत्सुधाभानोः दिशतु हृदयप्रसादं गौरीवदन प्रसादो नघ। अन्तर्गतस्य हर्षक्षीर समुद्रस्य कश्चन तरङ्गः हासो हरहरिणदृशो गतपङ्कं मम करोतु मनः। दिशि दिशि विसर्पदंशु प्रशमिततापं परास्तमालिन्यम्। कुशलानि प्रदिशतु नः पशुपति हृदयेश्वरी हसितम्। अन्तर्गतं च तिमिरं हरन्ति विघसन्ति रोहिणीकान्तं हसितानि गिरिशसुदृशो मम प्रबोधाय कल्पन्ताम्। भूषा तुषारदीधिति धीदित्यासः विहाय सोरागे विचरन् पुरहर तरुणी दरगासो मेघरत्वेन। रुद्राणी दरहसितान्यस्माकं संहरन्तु दुरितानि येषामुदयो दिवसो। भूषा पीयूष किरणस्य स्कन्दजननी मुखेन्दोरस्मान् पुष्णातु सुस्मितज्योत्स्ना मुनिमतिकैरविणीनाम् उल्लासकथा यदा यत्ता कमनीय कण्ठमाला। मुक्तामणि तारका वयस्यो नग कामान् वितरतु गौरी दरगासो नाम धवलांशुः। अनवद्य कण्ठमाला मुक्तावली किरण निवहसहावासी। हरदयिता दरगासो हरतु ममाशेषम् अज्ञानम्। ज्ञैवज्ञदृश्य उत्तम इलाधराधीश नन्दिनी हासः पूर्णं करोतु मानसम् अभिलाषं सर्वमस्माकम्। आलोकमात्रतो यः शङ्कर मसमास्त्र किङ्करं चक्रे अल्पोऽप्यनल्पकर्मा हासो नः पातु स शिवाय। स्मरमतरतमीशं यः करोति भावप्रसङ्गचातुर्या द्विजगणपुरस्कृतो व्यात् स शिवाहास प्रवक्ता नः। रदवास सारथी मां शरीकरैः पातु पार्वतीहासः पावकदृशं जिगीषोः पञ्चपृषत्कत्य सेनानीः शिवहृदय मर्मभेदी स्मितं तदद्रीश वंशमुक्तायाः दशनद्युति द्विगुणितश्रीकं शोकं धुनोतु मम। ब्रह्माण्डरङ्गभाजो नट्याः शिवसूत्रधार सहचर्याः श्रीवर्धनोऽनुलेपो मुखस्य हासः पुनात्वस्मान् अधर प्रवालशयने
नासाभरण प्रभाविलसिन्या रममाणोहर रमणीहास युवाहरतु नघ शोकम् अधरोष्टवेदिकायां नासाभरणांशु शाबकैः साकम् कुलमखिलमवतु खेलन् अद्रिसुताहास बालो नघ अनुलेपनस्य वीप्साद्विर्भावः कुचतटी दुकूलस्य हरतु हृदय व्यथा मे हसितं हर जीवितेश्वर्याग गिरिशांगराग भसितं स्वागत वचसाभिनन्ददादरतः गिरिजालीला हसितं गरीयसीं मेतनो तुधियम् दयितेन सल्लपन्त्याः सह तुहिन मरीचि शिशुकिरीटेन वागमृत बुद्बुदो व्यादलसो मामगभुवोहासः शुद्धः कुचाद्रिनिलयादपि मुक्ताहारतोहर पुरन्ध्राग वदन श्रीप्रासादे विलसन् हासोलसोवतु माम् व्यर्थीभूते चूते गतवति परिभूति मसित जलजाते अनिते सिद्धिमशोके कमलेपि गलज्जय श्रीके बहुधा बिभेद हृदयं हरस्य बाणेन येन सुमबाणः तदुमालीला हसितं मल्लीसुमस्तु मे भूत्यै अमलदरस्मित चिह्नास्ताः एताः सर्वमङ्गला आर्याः कमनीयतमा स्वसमा मुपतिष्ठन्ता मुमां देवी। दशमः स्तवकः केशादि पादान्तवर्णनं ललितावृत्तम्। संक्षालनाय हरितां विभूतये लोकत्रयस्य मदनाय धूर्जटेः कात्यायनी वदनतः शनैः शनैः निर्यन्ति शुभ्रहसितानि पान्तु नगाम् स्वल्पोऽपि दिक्षु किरणान् प्रसारयन् मन्दोऽपि बोधममलं ददत्सताम् शुभ्रोऽपि रागकृदनङ्गवैरिणो हासः पुराणसुदृशः पुनातु नघा चेतोहरोऽप्यति जुगुप्सितो भवेत् सर्वोऽपि जीवकलयायया विना सावन्यतां कथमपारचारुता पीयूष सिन्धु रखिलेन्द्र सुन्दरी अत्यल्पदेव वनितां च पार्थिवै भावैः वयं तुलयितुं न शक्नुमः तां किं पुनः सकलदेव सुन्दरी लोकाक्षिपारणतनु प्रभामुमाम् वर्षापयोदपटलस्य सांद्रता सूर्यात्मजोर्मिचय निम्नतुङ्गता काला हि भूमिपति दीर्घता च ते केशेषु भर्ग भवनेश्वरी त्रयम् ईशान सुन्दरि तवास्य मण्डला नीचैर्नितान्तम् अमृतांशुमण्डलम् को वा न कीर्तयति लोष्टपिण्डकं लोके निकृष्टमिह मानवीमुखात् बिभत्यमर्त्य भुवनस्तदीर्घिका पङ्केरुहाणि वदनायते बलिं
नो चेत् कथं भवति सौरभं महत् भिन्नेषु मेभ्य उरुकेशि ते मुखे गीर्वाणलोकतटिनी जलेरुहां गन्धे शुभे भवतु ते मनोरतिः लोकाधिराज्ञि तव वक्त्र सौरभे लोकाधिराज मनसस्तु सम्मदः को भाषतां तव सवित्री चारुतां यस्याः स्मितस्य द्युतिर्लवः यस्याः शरीररुचि सिन्धुवीचयः शम्पालताः पृथुलदीप्तिभूमयः लोकाम्बिके न विलसन्ति के पुरो मन्दस्मितस्य तवरो चिशां निधेः ये तु व्यधायिषत तेन पृष्ठतो हन्त्यैषु कापि तिमिरच्छटा भवेत् किं वारदावलिरुचिर्मुखस्य किं सम्पुल्लतावरधिय किमूर्मिका सन्तोषपादपसुमं नुशङ्करा प्रेमस्वरूपमुत देवि ते स्मितं दिक्षु प्रकाशपटलं वितन्वता कोटिप्रभाकर विभक्त तेजसा नेत्रेण ते विषमनेत्रवल्लभे पङ्केरुहं क उपमाति पण्डितः श्रीकन्नयेश तव लोचनाञ्चले भान्त्यादयादयितया प्रबोधितः एतं सवित्रि मम कञ्चनस्तवं श्रुत्वा तनोतु भरता वने श्रियम् स्वानासिका भवति युञ्जतां सतां संस्तम्भिनी चलतमस्य चक्षुषः त्वन्नासिका पुरगरस्य चक्षुषः संस्तम्भिनी भवति चित्रमम्बिके बिम्बप्रवालनवपल्लवादितः पीयूषसारभरणात् गुणाधिकः गोत्रस्य पुत्री शिवचित्तरञ्जकः श्रेष्ठो नितान्त मधराधरोऽपि ते दौर्वल्लिके जननि ते तटित्प्रभा मन्दारमाल्यमृदुतापहारिके निःशेषबन्ध दमनस्य धूर्जटेः बन्धाय भद्रचरिते बभूवतु हस्ताब्जयोस्तव मृदुत्वमद्भुतं गृह्णाति ये सदयमेव धूर्जटिः अत्यद्भुतं जननि दाढ्यमेतयोः शुम्भादिदर्पनिलयो ययोरभूत् राजन्तु ते कुचसुधा प्रपायिनो लोकस्य मातरनघाः सहस्रशः एतेषु कश्चन गजाननः कृती गायन्ति यं सकलदायि सत्करम् त्वन्नाभिकूपपतितां दृशं प्रभो नेतुं विनिर्मलगुणे पुनस्तटम् सौम्यत्वदीय हृदय प्रसारितः पाशस्सवित्री तव रोमराजिका त्वन्मध्यमो गगनलोक एव चेत् त्वद्दिव्यवैभवविदो न विस्मयः प्राज्ञैर्हि सुन्दरि पुरत्रयद्विषः त्वं देहिनी त्रिभुवनेन गीयसे नाभिह्रदाद् विगलितः कटीशिला भङ्गात् पुनः पतति किं द्विधा कृतः कान्तोरुयुग्ममिषतः सवित्रिते भावारिपूर इव शुण्डयोः समः जङ्घायुगं तव महेश नायिकेः लावण्य निर्झरि जगत्
विधायिके अन्तः परिस्फुरदगुप्तसुप्रभा बाणाढ्यतूणयुगलं रतीशितुः पुष्पास्त्रशासननिशान्तराग्नि ते लोकत्रयस्थकलकम्पनं बलं श्रोणीभरेण गमने किल श्रमं प्राप्नोषि केन तव तत्त्वमुच्यताम् यत्रैव नित्यविहृतेरभूद्रमा राजीवमन्दिरचरीति नामतः तन्मे सदा भणतु मङ्गलं शिवा पादाम्बुसम्भवममेय वैभवम् केशादिपादकमलान्तगायिनी कन्तुप्रशासननिशान्तनायिका अङ्गीकरोतु ललिता इमाः कृतीः गौरीकवेश्चरण कञ्जसेविनः एकादशः स्तबकः पादादिकेशान्तवर्णनम् आर्यावृत्तम् झषकेतुना प्रयुक्तः सम्मोहन चूर्णमुष्टिरीशाने दरहासोधर दुहितुः करोतु भुवनं वशेऽस्माकम् उपजीवद्भिः कान्ते लेशांस्ते जगति सुन्दरैर्भावैः उपमितुमङ्गानि तव प्रायो लज्जेम्बयतमानः अवतंस पल्लवतुलां बिभ्राणं श्रुतिनतभ्रुवः शिरसि चरणं व्रजामि शरणं वामं कामारि ललनायाः शङ्करनयनोन्मादन मतिमधुरं भाति मतिमतावर्ण्ये जङ्घायुगं भवत्याः कुसुमपृषत्कस्य सर्वस्वम् एकैकलोकने द्वयमन्योन्य स्मरणहेतुतामेति देवी भवस्य तवोरुः शुण्डा च गजेन्द्रवदनस्य नाकोवलग्नमीश्वरि कटिरवनिः भोगिनां जगल्नाभिः कुक्षौ न केवलं ते बहिरपि वपुषित्रयो लोकः मन्ये महाकृपाणं तव वेणीम् अचलपुत्रिमदनस्य असि धेनुकाविशङ्के निशिततराग्रां तुरोमालिम् द्विरदवदनेन पीतं षड्वदनेनाथ सकलभुवनेन अक्षम्य क्षीरामृतम् अम्बायाः कुचयुगं जयति जगदम्बलम्बमानां पार्श्वद्वितये तवागलाद्भाति सान्द्रग्रथितमनोज्ञप्रसूना मालेव भुजयुगली जानन्ति शक्तिमसुराः सुषमां सख्यो वदान्यता मृषयः मृदुतां तवाम्बा पाणेर्वेद सदेवः पुराम्भेत्ता कम्बुसदृगम्ब जगतां मणिवेशोडु स्रजाकृता कल्पः कंठो नघस्वरस्ते धूर्जटिदोः नयनकर्णहितः हरकान्ते वदनं ते दर्श्यं दर्श्यं वतंसा शीतांशुः पूर्णोऽप्यवापकृशतां प्रायेण सूयया शुष्कः चन्द्रं रणाय सकला चपलाक्षी वदनजाति राह्वयतां
तन्तु महसा मुखन्ते महेशकान्ते जिगायैकं वदनं कमलं तवेश्वरी कमलजयादर्पितं सुधाभानुं निर्चित्य कमलजाते रमलं मगधाजहार यशः लावण्यमरन्दाशा भ्रमद्भवालोकबम्भरम् परितः मुग्धं मुखारविन्दं जयति नगाधीश नन्दिन्याः शुद्धेन्दुसारनिर्मितम् अस्यार्थं ते भवानी बालमयौ सकलरमणीयसारैर्निर्मित मर्धान्तरं विधिना वदनं तवाद्रिदुहित विजिताय नताय शीतकिरणाय द्वारपपदवीं प्रददा वयमिह दरहासनामधरः ते ते वदन्तु सन्तो नयनं ताटङ्कमालयं मुकुटं कवयो वयं वदामः सितमहसं देवि ते हासं बिम्बाधरस्य शोभाम् अम्बायाः को नु वर्णयितु मीष्टे अन्तरपियां प्रविश्व प्रमथ पतेर्वितनुते रागम् गणपतये स्तनघटयोः पदकमले सप्तलोकभक्तेभ्यः अधरपुटे त्रिपुरजिते ददासि पीयूषमम्बत्वम् दृक्पीयूषतटिन्यां नासासे तौ विनिर्मिते विधिना भासां भवति शिवे ते मुखे विहारो निरातङ्कः कमलाविलासभवनं करुणाकेलिगृहं च कमनीये हरदयिते ते विनतहिते नयने जननि विजयेते सर्वाण्याप्यङ्गानि श्रीमन्ति तवेन्दुचूडकुलकान्ते कविनिवह विनुति पात्रे श्रोत्रे देवी श्रियावेव अपि कुटिलमलिनमुग्धः तव केशः पुत्रिगोत्र सूत्राम्नः बिभ्रत्सुमानिकान्यपि हृदयं भुवनप्रभोः हरति चरणादिकुन्तलान्तप्रकृष्टा सौन्दर्यगायिनी रेताः अङ्गीकरोतु शम्भोः अम्भोज दृगात्मजस्यार्याः द्वादशस्तबकः शृङ्गारवर्णनं रथोद्धतावृत्तम् शर्वधैर्यगुणशातशस्त्रिका शम्बरारिजयकेतुपट्टिका मन्दहासकलिका मदापदं पर्वतेन्द्रदुहितर्व्यपोहत् मुक्तभोगिकटकेन पाणिना मुग्धगात्रि परिगृह्यते करम् एकदा शशि किशोरशेखरः सञ्चचार रजताद्रिभूमिषु तस्य तत्र परितः परिभ्रमन् वल्लभां वकुलपुष्पचुम्बिनीं पार्वती त्वदलकोपमद्युतिः चञ्चरीकतरुणो मनोधुनोत् प्रेयसीं चपलचारुलोचनाम् उल्लिखन् वपुषि शृङ्गकोटिना त्वद्विलोकित निभैर्विलोकितैः धूर्जटे अमदयन् मनोमृगः मञ्जुकुञ्जभवनानि मालती
पुष्परेणुसुरभि समीरणः पेशलाचपिकबालकाकली मोहमीश्वरी हरस्यते निरे अग्रतः कुसुमशोभितालताग पार्श्वतस्त्वत्मगपालबालिके सर्वतो मदनशिञ्जिनी ध्वनिः धीरता कथमिवास्य वर्तताम् कीरकूजित समाकुले वने शम्भुमम्ब तव पार्श्ववर्तिनम् आजघानमकरध्वजः शरैः अर्दयन्त्य वसरेः शत्रवः ताडितो मकरकेतुनाशरैः अंसदेशमवलम्ब्य पाणिना एकहायनकुरङ्गुलोचना एकहायनकुरङ्गलोचना त्वामिदं किल जगादशङ्करः काकलीकलकलं करोत्यसौ बालचूतमधिरुह्य कोकिला वाचमुद्गिरसरोजलोचने गर्वमुन्नतमियं विमुञ्चतु फुल्लकुन्दमकरन्दवाहिनो मल्लिकामुकुलधूलिधारिणः कंपयन्ति शिशिवः समीरणाः पल्लवानि हृदयं च तन्वि मे वर्णनेन हृतचक्षुषश्रियः सुप्रसन्नमधुराकृतीनिते अङ्गकानि दयिते भजेर्भकः स्वेदबिन्दुहरणेन पानिलः तावदेव मम चेतसो मुदे बर्हमेदनघाग्निबर्हिणः यावदक्षिपतमेष विश्लधो गाहतेन कबरीबरी भरस्तवा राघवानधर एष सन्ततं निर्मलद्विजसमीपवर्त्यपि येभिरस्य सघनासतः प्रिये नेषदप्यपगतो निजो गुणः चक्षुषः सुददिते सगोत्रता कैरवै निशिदिने कुशेषयै काश्यपैरपि वसिष्ठबान्धवैः भूसुपर्वण इव द्विगोत्रिणः भूसुपर्वण इव द्विगोत्रिणः अल्पयाप्यति समर्थया स्मिता ज्योत्स्नया गगनगं हरत्तमः केवलं सुवचनामृतं किरश्चन्द्रबिम्ब तुषारमाननम् नित्यमब्जमुखिते परस्पर श्लिष्टमश्लध पटीकुटीरगं शर्वरीभयविवर्जितं स्थलीं चक्रवाकमिथुनं कुचद्वयम् लालनीयमयि देवमौलिभिः कोमलं चरणपल्लवद्वयं कच्चिदद्रि पुरुहूतपुत्रिके न स्थलीतुदति कर्कशातवः एवमादिवदति त्रिलोचने तन्मुखे लसति मौनमुद्रया आततान जलचारिकेतनो नर्तनं नगमगेन्द्रबालिके देवि ते पुरजितावतंसितः पारिजातकुसुमप्रजाकचः मानसं पुरजितो मुनाहृतं स्मर्यते क्वमलिनात्मनाकृतं ब्रह्मचर्यनियमादचञ्चला नायिका यदि उलायमर्दिनी ब्रह्मचर्यनियमादचञ्चला नायिका यदि लुलायमर्दिनी नायकश्च सुमबाणसूदनो वेदको रतिरहस्यमेतयोः
लोचनोत्सव विधौ विशारदे वारिदावरण दोषवर्जिते मर्दयत्यपि न भोगतं तमः शामिकारहित सुन्दराकृतौ भाति शीतकिरणस्तनन्धये प्राणनायक जटाकुटीजुषी शुभ्रपर्वततटे शुभांगी ते सम्मदाय न बभूव कानिशा शुभ्रपर्वततटे शुभांगी ते सम्मदाय न बभूव कानिशा सन्तु भूषण सुधांशुदीधिति सन्तु भूषण सुधांशुदीधिति व्यक्तमुग्ध मुखशोभयोमितः तानि तानि गिरिजा गिरीशयोः क्रीडितानि जगतो विभूतये मोदकादन परस्य सृष्टये क्रीडितं जननि वां किमप्यभूत् शक्तिभृत्तनय रत्नजन्मने किञ्चिदीश्वरि बभूव खेलनम् माधुरीरस परिप्लुता इमाः काव्यकण्ठविदुषो रथोद्धताः आदधत्वचलनाथ नन्दिनी मानसे कमपि मोदमुत्तमम्। समाप्तं च तृतीयं शतकम्। उमासहस्रं चतुर्थशतकं त्रयोदशस्तबकः कटाक्षः उपजातिवृत्तम् भवाम्बुधिं तारयताद्भवन्तं हासोद्भुतः कुञ्जरवक्त्रमातुः योहन्ति बिम्बाधरलङ्घनेऽपि व्यक्त्यालसत्वो हरितां तमांसि सक्तः सदा चन्द्रकलाकलापे सर्वेषु भूतेषु दयां दधानः गौरी कटाक्षो रमणो मुनिर्वा मदीयमज्ञानमपाकरोतु कृपावलोको नगकन्यकायाः करोतु मे निर्मलमन्तरङ्गं येनाङ्कितः शङ्कर एकतत्त्वं विश्वं लुलोके जगते जगौ च नगात्मजायाः करुणोर्मिशालीं दुगन्तसन्तान धुनीप्रवाहः भीष्मेण तप्तान् भवनामकेन ग्रीष्मेण युष्मां चिरीकरोतु अजस्रमार्द्रा दयां तरङ्गे यथा भवो निम्नगयोत्तमाङ्गे सन्तापशान्तिं भवसुन्दरी मे करोतु शीतेन विलोकितेन पुण्या सदापीश्वर एव सक्ता पतिव्रता साम्यमिता तवेक्षा कुलाचलाधीश कन्यके मे संहारमंहो विततेर्विधत्ताम् शर्वस्य रामे नियमेन हीना श्यामा तवेक्षा गणिकाङ्गनेव नीचेऽपि मर्त्ये निपतत्यनर्घां बिभर्तिना षोडशयः सुवर्णान् पद्मायताक्षी क्षितिधारि कन्ये कटाक्ष नामा तव कालसर्पः यं सन्दशत्येष जगत्समस्तं विस्मृत्य चागो न दधाति मोघम् ईषद्विषाशैल महेन्द्र कन्ये करोति मैत्रीं विषमायुधेन प्रभाषते पातकिनश्च पक्षे कुतः कटाक्षो
न तवाम्बमुग्धः कृपान्वितः कर्णसमीपचारी श्रीमान् सदा पुण्यजनानुकूलः साम्यं कुरूणामधिपस्य शम्भोः प्राणप्रिये ते भजते कटाक्षः कर्णान्तिकस्थोऽपि न धर्मवैरी कृष्णोऽपि मातर्नकुलं न पाति शीतोऽपि सन्दीपयति स्मराग्निं हरस्यते शैलसुते कटाक्षः अयं कटाक्षस्तवतो यवागः कारुण्यकाले परिजृम्भमानः गृहेषु लीनान् सुखिनो विहाय निराश्रयन् सिञ्चति विश्वमातः कस्यापि वाचा वपुषा बलेन समस्य सर्वैरपि यन्निदेशाः अम्बोधिवेलास्वपि न स्खलन्ति शम्भो प्रियेयं तव दृक्प्रसादः द्वारेषु तेषां विचरन्ति शूराः सौधेषु सारङ्गदृशः तरुण्यः प्रगल्भवाचः कवयः सभासु शर्वाणि ते येषु कृपाकटाक्षः यत्राम्बते कोऽपि कटाक्षलेशः स दुर्जयः सङ्गर श्रीनिशूरः पूर्वं दिवं पूरयति द्विषभिः ततो यशोभिः भुवमिन्दुगौरैः यं तारकान्तकलापकान्ते न लोकसे कोऽपि न लोकते तं यं लोकसे तेन विलोकितोऽपि श्रियं समृद्धां समुपैति लोकः सुधां हसन्ति मधुचाक्षिपन्ति यशोहरन्ति वनिताधरस्य परिष्करोत्यस्य कवित्वधारा मुखं हरप्रेयसि लोकसेयम् सर्वेन्द्रियानन्दकरी पुरन्ध्री विद्यानवद्या विपुला च लक्ष्मीः इयं त्रिरत्नी पुरुषस्य यस्या दुर्गे त्वया दृष्टमिमं तु विद्मः मुदाक्षिपस्य द्रिसुते कटाक्षा कैलासकान्तार महीरुहेषु इतः किरेशत् तव नास्ति हानिः सिद्ध्यत्यभीष्टं च समस्तमस्यां शीताचलाधीश कुमारी शीतः संरक्षणे संश्रितमानवानां दुर्दश्य दुष्टासुरमर्दनेषु नितान्तमुष्णश्च तवावलोकः रुषा समेतं विदधाति नाशं करोति पोषं कृपया सनाथम् अम्बौषधस्येव तवेक्षितस्य योगस्य भेदेन गुणस्य भेदः नाशाय तुल्योद्धत कामलोभ क्रोधत्रिदोषस्य भवामयस्य शिवप्रिये वीक्षित भेषजन्ते क्रीणानि भक्त्या वदभोक्यत्या अभिष्टुतां चारण सिद्धसङ्घैः त्रिष्टुविशेषा अपि मर्त्यसूनोः कृपाकटाक्षैर्विनतान् पुनानां कपर्दिनः सम्मदयन्तु कान्ताम्। चतुर्दशहस्तबकः काली गौरी कुण्डलिनी च उपगीति वृत्तम्। कारणमखिलमतीनां वारणमन्तर्लसत्तमसः मन्दस्मितं महेश्वर सुदृशो मे श्रेयसे भवतु विद्वतस्तनुगात्री वज्रमयी पुष्पसुकुमारी
सर्वस्य शक्तिरबला काली गौर्यम्बिका जयति तामाहुर्जगदम्बां गौरीं केचित् परे कालीं सा गौरी महिलातनु रम्बरतनुरुच्यते काली पाचकशक्तेः काल्याः केवललिङ्गेन भिद्यते कालः यत्पातकतो गभीराद् भुवने सर्वेऽपि परिणामाः सर्वभुवनाशयत्वात् काली नाम्ना दिगन्येन लोके तु व्यवहरणं विदुषां दिक्कालयोर्भाक्तम् दिगदिति रगाद्यखण्डा परिणमयित्री स्मृता काली दक्षस्यैका दुहिता साध्वे गुणभेदमुग्धदृशाम् देहे देहे सेयं कुण्डलिनी नाम जगदम्बा सा स्वपिति संसृतिमतां युञ्जानानां प्रबुद्धा स्यात् मूलाधारादग्निः ज्वलति शिरस्तः शशी द्रवति कुण्डलिनी मयि मन्ये वीणाशयनात् प्रबुद्धेयं यद् द्रवति तत्र किं त्वं किं तत्र त्वमसि यज्ज्वलति किमु तत्रासि महेश्वरी यदुभयमेतद्विजानाति एतावग्निशोमौ ज्वालाभिश्चन्द्रिकाभिरपि आवृणुतः तनुमनयोः व्यक्तित्वं मे पशुर्भवतु अग्निस्त्वं सोमस्त्वं त्वमधोज्वलसि द्रवस्यूर्ध्वम् अमृतमनयोः फलं त्वं तस्य दभो क्रीचिदम्बत्वं किन्नु सुकृतं मया कृतमखिलेश्वरी किं तपस्तप्तम् क्रीडयसि मां प्रतिक्षणम् आनन्दसुधा निधावन्तः क्षान्तं किं मम दुरितं शान्तं किं देवि ते स्वान्तम् अनुगृह्णासि विचित्रं मामपि अपराधिनां प्रथमम् काले काले सन्ध्यारूपा नोपासिता भवति विच्छिन्नः स्मार्ताग्निः त्रेताकृत एव वह्नीनां दातुं नार्जितमन्नं बहुदेवेभ्यश्च भूतेभ्यः यत्किञ्चिदार्जितं वा कलत्र पुत्रान्वितोऽस्यामि कश्चिदपि पापहारी न पुरश्चरितश्च ते मन्त्रः कं गुणमभिलक्ष्य मम प्रबुद्धसेऽन्तर्जगन्मातः तव मयि पृथक् तनूज प्रेमा चेत् पक्षपातोऽयम् अथवा सतां निसर्गः सोऽयं त्वयि चाम्ब सम्भाव्यः लक्ष्यं विनैव मन्त्रः किं सिद्ध्यति कोटिशोऽप्युक्तः दद्मः तद्यदि लक्ष्यं तव रूपं गलतिघा मन्त्रः संकल्पानां वाचामनुभूतीनां च यन्मूलं यत्र प्राणो बद्धः तल्लक्ष्यं देवी ते रूपम् नैसर्गिक स्ववृत्तेः अहङ्कृतेः मूलमन्विष्य त्वां किल साक्षात् कुरुते रमणमहर्षेरियं दृष्टिः मन्ये पर्वतकन्ये मम सेयम् अहङ्कृतिर्महति
अवतरता वर्षगणैरपि तन्मूलं न लब्धमगो। एष प्रौढो भगवति बहुलं गर्जत्यहङ्कारः एतस्मिन्नयि काले भवति च बोधिकुण्डलिनी तव पश्चात् सम्भूतिं जानाति न सोऽयमद्यापि प्रागिव गर्जति धीरं बिभेति मृत्योर्ननेदिष्ठात् अतिपुष्टमहत्कारं पशुमेतं तुभ्यमर्पयते प्रमथपति प्राणेश्वरी गणपति रेकान्तभक्तोऽयम् उपगीतयो गणपतेः उपतिष्ठन्ताम् इमाः प्रीत्या उत्सवसहस्रलोलाम् उकार वाच्यस्य गृहनाथा। पंचदशः स्तवकः शक्तेः स्वागतं स्वागतावृत्तम्। आपदाम् अपहरन्तु तप्तिं नः सम्पदाम् अपि दिशन्तु समृद्धिं दन्तकुन्दरुचि दत्तबलानि व्योमकेश सुदृशो हसितानि अल्पमपि अधिकशक्ति समृद्धं मन्दमपि अधिकसूक्ष्मविसारं सुस्मितं स्मर विरोधि रमण्याः कल्पतां मम कुलस्य शुभायाम् पुष्कराद्रविमतो भुवमेतां भूमितस्य शधरं क्रममाणा नैव मुञ्चति पदं बत पूर्वं नोत्तरं व्रजति नेश पुरन्ध्री भूषणे स्विव सवित्रि सुवर्णं मृत्तिकामिव घटेष्वखिलेषु विश्ववस्तुषु निरस्तविशेषां देवी पश्यति सतिं विबुधस्त्वां किटभूतमखिलेश्वर जाये दृश्यजातमखिलं निजपाके प्राणबुद्धिमनसा मिहवर्गः सारभूत इति सूरिजनोक्तः सारमीश्वरि तिलेष्विव तैलं विग्रहेषु निशिलेषु निगूढम् ये धिया मतनतो विदुरेकं ते भवन्ति विबुधास्त्वयि लीनाः आयसं त्रिभुवनेश्वरि पिण्डं वह्निनेव तपसा तनुपिण्डं यस्य चिज्ज्वलजालमयं स्यात् तप्तमम्ब सतवालय भूतः यो रणेर्मदनतो अतिपवित्रं वीतिहोत्रमिव वीतकलङ्कः प्राणमुज्ज्वलयति स्वशरीरात् त्वामसावभय देहति यष्टुं प्राणताश्वसितमेव विचार्य कुर्वता करणमेव निभाल्यं गच्छता गमनमेव विशोध्यं ततनौ मतनमागमबोध्यं यो रसं पिबति मूर्धसरोजात् सोमपोयमनघ प्रयतात्मा अग्निहोत्रमखिलेश्वरि नित्यं मूलकुण्डदहन स्थितिरस्या चिन्मयी पिबसि सोममिमं किं सोमयेव किमसावसि मातः पीयसे पिबसि च स्वयमेका पेयपातृयुगलं किमु भूत्वा तैजसं कनकमग्निवितप्तं तेज एव कनकाङ्गि यथा स्यात् मोदरूपकलया तव तप्तं तन्मयं भवति मोदजपिण्डम् कापि मोदलहरी तव वीची निर्गता दशसुतार सुधाब्धेः
पूरयत्यखिलमम्ब शरीरं नेहवेद्मि परमे जडभागम् सेयमुत्तमतमानि पतन्ति शीतला दशशतारपयोदात् प्रेरितादखिलराज्ञि भवत्या बुद्धिसस्यमवताद्रसवृष्टिः दुग्धसिन्धुमथनादमृतं वा शब्दसिन्धुमदनात् प्रणवो वा लभ्यते सुकृतिभिस्तव वीचिः मूर्धकञ्जमदनात् रस एषः अस्तिषु प्रवहति प्रतिवेगं मज्जसारममृतं विदधान बिभ्रति मदमनुष्णमदोषं मूर्धकञ्जनिलये तव धारा तैत्तिरीयकथितो रसलाभः सोऽयमेव सकलागमवर्ण्ये एतदेव शशिमण्डलनाथे तन्त्रभाषितपरामृतपानं मूर्धसोममजरामररूपे युक्तवीक्षणकरेण निपीड्य शम्भुसुन्दरि सुनोमि धिनोमि त्वां प्रदीप्तकुलकुण्ड निशान्ताम् दृष्टिरेव रविदीधितिरुग्रा शीर्षकञ्जशशिनं प्रविशन्ति शीतलामृतमयी खलु भूत्वा योगिनो द्रवति मोदकलाते मूर्धनिद्रवसि योगयुतानां चक्षुषि ज्वलसि शङ्करभामे तिष्ठसि स्थिरपदाकुलकुण्डे बाह्यतः स्खलसि नैव कदापि सा यदि द्रवति मोदकला स्यात् सा यदि ज्वलति चित्कलिका स्यात् सा परा स्थिरपदा यदि तिष्ठा त्यक्षरा भवति काचन सत्ता पश्यता नयनमण्डलवृत्तिं गृह्यसे त्वमचलाधिपकन्ये जानता दशशतारविलासं स्पृश्यसे विदितमम्बरहस्यं व्याप्तशक्त्यसुबलेन लसन्ति भानुबिम्बनयनेन तपन्ति चन्द्रबिम्बमनसा विहरन्ति सा पुनर्जयति मूर्ध्नि वसन्ति स्वागतं सकललोकनुतायै स्वागतं भुवनराजमहिष्यै स्वागतं मयि भृशं सदयायै स्वागतं दशशतारमितायै सत्कवीक्षितिभुजो ललिताभिः स्वागताभिरनगाभिरिमाभिः स्वागतं भणितमस्तु भवान्यै खेलनाय शिरये तदितायै षोडशः स्तवकः अध्यात्मं शक्तिवैभवं कुमारललितावृत्तम् महो विगतमोहं महेशमहिलायाः स्मितं वितनुतान्मे गृहेषु महमग्र्यं यद्बहुलगोलं जगल्लघुदधान पितामह मुखैरप्यखण्डितविधान अदुष्टचरितेभ्यः शुभान्यभिदधान कुलानि मलिनानां हतानि विदधान दुकूलम् अरुणांशुप्रभं परिदधान हरस्य रजताद्रिक्षितीशितुः अधान मुनीन्द्रकृततन्त्रप्रसिद्ध बहुदान उमाबलमलं नस्तनोत्वतुलमान निरस्तविषयां यद्दधाति मतिकीलां समस्तजगदीशे धृतिस्तवमतेयं श्रुता प्रवणचित्तं स्मृता नरमपापं
धृता हृदि विधस्ते गतस्वपरभावम् अहं मतितटिन्याः सतामवनिमूलं त्वमेव किल सेयं महर्षिरमणोक्तिः अहं मतिलताया त्वयीशवधुकन्दे स्थितोऽम्बभुवनस्य प्रविदन्ति रहस्यं यदेतदखिलाम्ब प्रसिद्धमिव दृश्यं तवैव किल जालं गतो भणति मूलम् प्रपश्यसि पराचि जगद्विविधभेदं स्वतः किमपि नान्यत् प्रतीचि पुरतस्ते स्तुता भवसि शश्वत् स्मृता च भजने त्वं धृता भवसि योगे तथा भवसि बोधे स्तुता दिशसि कामं स्मृता हरसि पापं धृतासि अधिकशक्त्यै तथा भवसि मुक्त्यै विशुध्यति यतासि प्रमाद्यति न शुद्धः प्रमादरहितस्य स्फुटे लससि कञ्जे स्फुटं यदि सरोजं नटीव पटुनाट्यं करोषि यत बुद्धेः जगज्जननि शीर्षे शिरोगतमिदं नख प्रफुल्ल मयि पद्मम् अनल्पमकरन्दं त्वमम्भ भवभृङ्गी सरोजमतुदन्ति पिबाम्बमकरन्दं महामधुकरित्वं भजेर्मदममन्दम् अमङ्गलमितः प्राङ्मयेश वधुभुक्तम् इतः परममेये सुखान्यनुभवत्वम् अहङ्कृतिवशान्मे चिदीश्वरि पुराभूत् तवा भवदिदानीं ममास्ति न विभुत्वं यदा भवदीयं मे तदान्वभवदार्तिं तवेश्वरि भवन्ति भुनक्तुषम् इदानीम् करोतु इयम् अहन्ता विवादमधुनापि तथापि पुरतस्ते महेश्वरि विवीर्या इयं च तव बुद्धेः यतो भवति वृत्तिः इमामपि कुरु स्वां क्षमावति विरोषा सुधाब्दिरिह मातस्तरङ्गशतमाली चिदभ्रपुरमत्र प्रभापदमदभ्रम् कुरु त्वमिदमेकं निजालयशतेषु सवित्रिविहरास्मिन् यथेष्टमयि देहे कुमारललितानां कृतिर्गणपतीया करोतु मुदमेष कपर्दिदयितायाः समाप्तं च चतुर्थशतकम्।